अथ श्री प्रपंच सारे षड्विंश अथ प्रवक्ष्यते मंत्रो दक्षिणामूर्ति संयक जपतामिष्ट संसिद्धि विधान सुरपादप अत्रिहि क्षणा कालकर्णा कामिका युग्रये बुद्ध्या मध्यगताः स्युर्भ्यम् बटमूलनिवासिने नैधातृनिरताङ्गाय नमो रुद्राय शम्भवे तारशक्तिनिबद्धोऽयम् मन्त्रः षट्त्रिंशदक्षरः शुकः प्रोक्तो मुनिश्चन्दोऽनुष्टुप् च समुदाहृतम् दक्षिणामूर्तिरुद्रोऽस्य देवतासमुदीरिता तारशक्त्यादिकैरहाङ्गाद्यन्तैर्मन्त्राक्षरैः क्रमात् ऋत्वक्षिबसु गुणवर्णैर्विभागशः मन्त्री कुर्यात् षडङ्गानि जाति युंजि समाहितः कालिक श्रुति दृग्गंड द्वयनासास्य के दोह संधि कंठस्तन हृन्ना भी कट्यं धुशुक्रमात् पत्संधिशु पुनर्द्वाभ्यां मंत्र विद्व्यापकं न्यसेत् एवं न्यस्त शरीरोथ चिन्तयेन्मन्त्रदेवताम् मुद्राम् भद्रार्थदात्रीम् सपरशुहरिणाम् बाहुभिर्बाहुमेकम् जान्वासक्तम् दधानो भुजगबरसमाबद्धकक्ष्यो बटाधः आसीनश्चन्द्रखण्डप्रतिघटितजटः क्षीरगौरस्त्रिनेत्रो दद्यादाद्यैशुकाद्यैर्मुनिभिरभिनुतो भावशुद्धिम् भवो नः प्राक्प्रोक्तविधानेन च सम्यक् सम्पूज्य साधुकलशाद्यैः कृतसन्दीक्षो मन्त्री जप्यादेनम् मनुम् समाहितधीः द्वात्रिंशदयुतमानम् जप्याच्च जुहोतु तद्दशांशमितैः दुग्धाप्लुतैस्तिलैर्वा साज्येन पयोऽन्धसाद्वयेनापि जप्त्वैवम् मन्त्रमेनम् दिनमनुगिरिशं पूजयित्वा च हुत्वा नत्वा स्तुत्वा मनोवाक्तनुभिरवहितः प्राप्य कामानशेषान् व्याख्याता चागमानाम् भुवि साधु वेदान्तवेदी वादीप्सोऽद्वैतविद्या विमलतरमतिर्याति शैवम् पदम् तत् जीवशिखिकरणरेफान्प्रतिवीप्स्य प्रादिकांश्च पुनरपितान् स्तानेव तरान्तिकान् सतनुरूपान् आभाष्यचटप्रचट सकहबमौ बन्धघातयौ वीप्स्य प्रोक्त्वा बर्मास्त्रावधि शक्तिपूर्वकं मन्त्रम् ऋषिरस्याघोराख्यः सम्प्रोक्तस्तिष्ठुमुच्यते छन्दः रुद्रोऽप्यघोरपूर्वः समीरितो देवता तथास्य मनोः हृत्पञ्चभिस्तदर्णैः शिरो हि षड्भिः शिखा तथा दशभिः तावद्भिरेव कवचम् दृगष्टभिर्द्वादशभिरपि कद्रिगास्य कंठरिन्ना भ्यंधुरुशु जानुजंघयो हो पदयो हो एकादशदाभिन्नेर विग्रहे मंत्री पञ्चभीरथो सशढ़भिर द्वाभ्याम अप्यष्ट षड्भिर्द्वाभ्याम् च भेदितैः क्रमशः कालाभ्राभः कराग्रैः परशुडमरुकौ खड्गखेटौ च बाणे शूलम् कपालम् दधदति भयदो स्त्रिनेत्रः रक्ताकाराम्बरो हि प्रवरघटितगात्रोरिनाग्रहादीन् खादन्निष्टार्थदायि भवदनभिमतश्चित्तये स्यादघोरः स्वच्छो मुमुक्षोऽस्तु भवेदघोरः काम्यक्रियायामपि र वर्णः कृष्णोऽभिचारे ग्रहभैकृते च प्रोक्तो जपः स्यादपि लक्षमाणम् घृतावसिक्तैस्तिलतण्डुलैश्च जपावसाने जुहुयाद्दशांशम् घृतप्लुतैर्बाधः विर्भिरेवम् तावत् प्रजूहन् समुपैति कामान् हृल्लेखास्थितसाध्याक्षरबिलसत्कर्णिकम् कलावीतम् वर्गाष्टकात्तकेसर मन्त्ये सह लक्षयाक्षरोल्लसितम् मन्त्राक्षरत्र च तद्बाह्ये बन्निपुटाश्रि समाश्रित कवचास्त्रम् प्रतिविलिख्य यन्त्रमिदम् कृत्वा समाप्य मण्डलमत्र विनिक्षिप्य पूरयेत्कलशम् पीठेऽपि नागपाणेर्गव्यैर्वा क्वाथ क्लिप्ततोयैर्वा अङ्गावृतेरनुचहेतिभिरीरिताभिः पश्चाच्च मातृभिरथापि दिशाधिनाथैः सम्पूजयीत षडक्षरोक्तो मार्गेण वा मनुपरिस्फुरणाय मन्त्री आज्यापामार्गसमित्तिलसर्षप पायसाज्यकैश्च पृथक् रात्रौ सहश्रहोमाद्भूतद्रोहादिशान्तिरुद्दिष्टा सित किंशुकनिर्गुण्डी कनकापामार्गजन्मनाम् समिधाम् पृथगपि सहस्रहोमान्निग्रह मोक्षोऽचिराद् ग्रहाणाम् स्यात् गव्याक्तैर्जुहुयात्पृथग्दशशतम् मन्त्री मयूरेध्मकैर्भूयस्तैश्चतुरङ्गुलैश्च शिवपञ्चम्याम् निशायाम् हुनेत् सर्पर्मार्गसपञ्चगभ्यचरुभिः सर्पिः ससंपातकं हुत्वा तत्प्रतिभोजयेत्प्रतिशमम् यान्त्येव सर्वे ग्रहाः षट्कोणे कर्णिकायाम् स्फुरयुगलभृताम् साध्यगर्भाम् च शक्तिम् कोणाग्रे प्रस्फुरद्वन्द्वकमथ विलिखेन्मन्त्रवर्णान्दलेषु षड्वेद द्वन्द्वषड्वेदकचतुर्युगषट्सङ्ख्यकान्बाह्यषट्के चतुर्युग तदेतद् ग्रहगदभयहृद्यन्त्रमाघोरमाहुः न च रिपवो न च रोगा नाग्रहपीडा न ना शस्त्रबाधा च न क्ष्वेलरुजामर्त्यान्स्पृशन्त्यघोरास्त्रमन्त्रजापरान् तस्मादघोरास्त्रमनुम् प्रजप्यात् समर्चयेत्तद्विहितम् यथावत् हुनेच्च तेनैव समस्तवाञ्छा संसिद्धये चाथ विमुक्तये च ख सप्तमः द्वीन्दुयुतो ध्रुवादिकः मनुः स्वयम् मृत्युजयात्मकः स्फुटम् समीरितः साधकरक्षणक्षमः ऋषिरस्य कहोलाख्य छन्दो देव्यादिका च गायत्री स्याद्देवता च मृत्युम् जय रुद्रोऽङ्गान्यथा चरेद्भृगुणा स्फुटितनलिनसंस्थम् मौलिबद्धेन्दुरेखा गलदमृतजलार्दम् चन्द्रवह्न्यर्कनेत्रम् स्वकरकलितमुद्रापाशवेदाक्षमालम् स्फटिकरजत मुक्ता गौरमीशम् नमामि जप् तव्योऽयं मन्त्रपर्यस्त्रिलक्षम् दीक्षापूर्वम् होमकृत्स्याद्दशांशैः दुग्धाज्याक्तैः शुद्धखण्डैर्गलूच्या गुर्वादेशात् साधको हव्यवाहे

सिद्धो मन्त्रोक्तमूर्तिविहितमनुः सम्भावयेन्निजान्तर्योगम् कृत्यापमृत्युनाशकरम् तारनालमथमध्यपत्रगम् हाद्यकर्णिकयुतम् क्रमोत्क्रमात् चिन्तयेन्नियतमन्तराशिवम् नीरुजे च नियतायुषेब्जयोः ऊर्ध्वाधः प्रोतपद्मद्वयदलनिचितै रक्षराद्यैर्ध्रुवाद्यै राद्यन्तैर्मन्द मन्द प्रतिगलितसुधापूरसंसिच्यमानम् ईशानम् सूक्ष्मरूपम् विमलतरशुषुम्नान्तरा सन्निषण्णम् ध्यायन्नाप्नोति रोगैर्नियतपरिहृतः सञ्जपाद्दीर्घमायुः आदौ तारम् विलिखतु ससाध्याह्हयम् कर्णिकायाम् दिक्पत्रेष्वप्यपरमपरम् चापि तत्कोणकेषु भूयो भूमेः पुरमनुमृगाङ्कम् तदश्रेषु जप्त्वा बन्धम् ग्रहगदबविषध्वंसि यन्त्रम् तदेतत् इति कृतयन्त्रविभूषितमण्डलमध्ये निधाय कलशमपि आपूर्य चाभिषिञ्चेच्छ्रीवश्यकरम् ग्रहाभिचारहरं ततश्चिन्नोद्भवानां तु समिद्भिश्चतुरङ्गुलैः दुग्धासिक्तैः समिद्धेऽग्नौ षट्सहस्रद्वयम् हुनेत् यस्तु बह्नौ जुहोत्येवम् यावत्सङ्ख्येन साधकः तावत्सङ्ख्यैः सुधाकुम्भैरग्निः प्रीणातिशङ्करम् आप्यायुतोऽग्निना शर्पः साधकस्येप्सितान्बरान् प्रदद्यादायुराद्यांश्च प्रलयान्तिकान् मन्त्रान्ते साध्याख्याम् पालयुगलम् प्रतीपमपि मन्त्रम् प्रोक्त्वा समापयेन्मनु मयमपि मृत्युञ्जयाह्हयो मन्त्रः अथवा मलकमलपुटान्तरितम् शिशुवेषभूषणम् रुद्रम् ध्यात्वाजप्याद्यथावद् भूतकृत्या मृत्युनाशनम् दृष्टम् चतुरङ्गुलपरिमाणैरमृताखण्डैरथार्कसाहस्रम् जुहुयाच्च दुग्धसिक्तै ोग्यायायुषे च लक्ष्म्यै च अमृता वटतिलदूर्वाः पयोघृतम् पायसम् क्रमेणेति सप्तद्रव्याण्युक्तान्येतैर्जुहुयात् सहस्रतयम् तीव्रे ज्वरे घोरतरे विचारे सोन्मादके दाहगदे च मोहे तनोति तनोऽतिशान्तिम् न चिरेण होमः सञ्जीवनम् चाब्दशतप्रमाणम् सम्भोजयेद्धूमदिने च विप्रान् सप्ताधिकान् स्वादुभिरन्न जातैः सतर्णकागाश्च हुतावसाने दद्याद्विजेभ्यो हुतकर्मकृद्भ्यः निजजन्मदिने शतं शतं यो जुहुयाद्रव्यवरैः ससप्तसङ्ख्यैः मधुरैरपि भोजयेच्च विप्रा नभि वाञ्छिन्नियमे न दीर्घमायुः अथवा सप्तभिरेतैर्द्रव्यैरेकेन वा सहस्रतयम् जन्मर्क्षे होममातरान्निरुपद्रवमुत्तमम् ब्रजेदायुः दूर्वात्रितयैर्जुहयान् मन्त्रविदेकादशाहुतीर्दिनशः जित्वापमृत्युरोगान् प्रयात्यसावायुषश्च दैर्घ्यमपि जन्मर्क्षाणाम् त्रितये छिन्ना काश्मर्यबकुलकैर्ध्मैः क्रमशो हुनेत्सहस्रम् नश्यन्त्यपमृत्युरोगदुरितानि सितसिद्धार्थसहस्राहुत्या नश्यन्त्युपद्रवाज्वरजाः तद्वदपामार्गहुता मृत्युञ्जयमप्यरोगताम् लभते प्रोक्तैर्ध्यानजपार्चनाहुतविधानाद्यैश्च मृत्युञ्जयम् यो मन्त्री प्रभजन्मनुम् प्रतिदिनम् प्रातः प्रसन्नाशयः तस्येष्टानि भवन्ति संश्रितिरपि स्फीता च पुत्रादयः सम्पन्नः सुसुखी च जीवति चिरम् देहापदि श्रीमत परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत पूज्यपाद शिष्यस्य श्रीमत शंकर भगवत कृतौ प्रपंच सारे षड्विंशः पटलः